अध सदस्यम् आचम्य पूर्वोक्त एवं गुणविशेषणविशिष्टायां शुभतिथौ मम विवाहमध्ये महदाशीर्वचनसमये अष्टदिक्पालकसहित श्रीमहासरस्वती देवता प्रीत्यर्थम् अष्टदिक्पालकसहित श्रीमहासरस्वती देवता पूजां करिष्ये। गणपतिपूजां कृत्वा एकस्मिन् मण्डपे मध्ये सरस्वतीं प्रणो देवी इति मन्त्रेण बाह्या ब्रह्मजज्ञानमिति ब्रह्माणं चावाह्या प्रागाद्यष्टदिक्षु दिक्पालकमन्त्रैः इंद्रादिदिक्पालकानावाह्या षोडशोपचारपूजां कुर्यात्। ततः वधूवराभ्यां नूतनवस्त्राणि यथा विभवं रजतपात्राणि च दद्यात् तथा सभायां विद्यमानेभ्यः विद्वद्भ्यः एवमर्चयेत्। यजमानः उत्थाय पुष्पाक्षतान् गृहीत्वा सर्वेषां महाजनानां श्रीमहाविष्णुस्वरूपाणां ब्राह्मणानां सर्वत्र इमान्यासनानि सुखासनानि ओम तथा